श्रीमद्भागवत् एकादशस्कन्धः अथाष्टाविंशोऽध्यायः श्रीभगवानुवाच परस्वभावकर्माणि न प्रशंसेन्न गर्हयेत् विश्वमेकात्मकं पश्यन् प्रकृत्या पुरुषेण च परस्वभावकर्माणि यः प्रशंसति निन्दति स आशु भ्रश्यते स्वार्थादसत्यभिनिवेशतः तैजसे निद्रयापन्ने पिण्डस्थो नष्टचेतनः मायां प्राप्नोति मृत्युं वा तद्वन्नानार्थदृक्पुमान् किं भद्रम् किमभद्रं वा द्वैतस्यावस्तुनः कियत् वाचोदितं तदनृतं मनसाध्यातमेव च छायाप्रत्याह्वया यसन्तोऽप्यर्थकारिणः एवं देहादयो भावा यच्छन्त्यामृत्युतो भयम् आत्मैव तदिदं विश्वं सृज्यते सृजति प्रभुः त्रायते विश्वात्मा ह्रियते हरतीश्वरः तस्मान्न ह्यात्मनोऽन्यस्मादन्यो भावो निरूपितः निरूपितेयं त्रिविधा निर्मूला भातिरात्मनि गुणमयं विद्धि त्रिविधं मायया कृतम् एतद्विद्वान्मदुदितं ज्ञानविज्ञाननैपुणं न निन्दति न च स्तौति लोके चरति सूर्यवत् प्रत्यक्षेणानुमानेन निगमेनात्मसंविदा आद्यन्तवदसज्ञात्वा निस्सङ्गो विचरेदिह उद्धव उवाच नैवात्मनो न देहस्य अनात्मस्वदृशोरीश कस्य स्यादुपलभ्यते आत्माव्ययो गुणः शुद्धः स्वयं ज्योतिरनावृतः अग्निवद्दारुवदच्चिद्देहः कस्येह संसृतिः श्रीभगवानुवाच यावद्देहेन्द्रियप्राणैरात्मनः सन्निकर्षणं संसारः फलवांस्तावदपार्थोऽप्यविवेकिनः अर्थे ह्यविद्यमानेऽपि संस्कृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा यथा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थभृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते शोकहर्षभयक्रोधलोभमोहस्पृहादयः अहंकारस्य दृश्यन्ते जन्ममृत्युश्चनात्मनः देहेन्द्रियप्राणमनोऽभिमानो जीवोऽन्तरात्मा गुणकर्ममूर्तिः सूत्रं महानित्युरुधेव गीतः संसार आधावति कालतन्त्रः अमूलमेतद् बहुरूपतं मनो प्राणशरीरकर्म ज्ञानासिनोपासनयाशितेनच्छित्वा मुनिर्गां विचरत्यतृष्णः ज्ञानं विवेको निगमस्तपश्च प्रत्यक्षमैतिह्यमथानुमानम् अद्यन्तयोरस्य यदेव केवलं कालश्च हेतुश्च तदेव मध्ये यथा हिरण्यं स्वकृतं पुरस्तात् पश्चाच्च सर्वस्य हिरण्मयस्य तदेव मध्ये व्यवहार्यमाणं नानापदेशैरहमस्य तद्वत् विज्ञानमेतत्त्रियमस्थमङ्ग गुणत्रयं कारणकार्यकर्तृ समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्यं न यत् पुरस्तादुतयन्न पश्चान्मध्ये च तन्न व्यपदेशमात्रम् भूतं प्रसिद्धञ्च परेण यद्यत् यत् तदेव तत्स्यादिति मे मनीषा अविद्यमानोऽप्यवभासते यो वैकारिको राजससर्ग एषः ब्रह्मस्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मविकारचित्रम् एवं स्फुटं ब्रह्मविवेकहेतुभिः परापवादेन विशारदेन छित्त्वात्मसन्देहमुपारमेत स्वानन्दतुष्टोऽखिलकामुकेभ्यः नात्मा वपुः पार्थिवमिन्द्रियाणि देवाह्यसुर्वायुजलं हुताशः मनोन्नमात्रं धिषणा च सत्वमहङ्कृतिः खम् क्षितिरर्थसाम्यं समाहितैः कः करणैर्गुणात्मभिर्गुणो भवेन्मत्सुविविक्तदाम्नः विक्षिप्यमाणैरुतकिन्नुदूषणं घनैरुपेतैर्विगतैरवेः किं यथा नभो वायुवनलाम्बुभूगणैर्गतागतैर्वर्तुगुणैर्न सज्जते तथाक्षरं सत्त्वरजस्तमोमलैरहं मतेः संसृतिहेतुभिः परं तथापि सङ्गः परिवर्जनीयो गुणेषु मायारचितेषु तावत् मद्भक्तियोगेन दृढेन यावद् रजो निरस्येत मनःकषायः यथामयो साधु चिकित्सितो नृणां पुनः पुनः सन्तुदतिप्ररोहन् एवं मनोपक्वकषाय कर्म कुयोगिनं विध्यति सर्वसङ्गम् कुयोगिनो ये विहितान्तरायैर्मनुष्यभूतैस्त्रिदशोपसृष्टैः ते प्राक्तनाभ्यासबलेन भूयो युञ्जन्ति योगं न तु कर्मतन्त्रं करोति कर्म क्रियते च जन्तुः केनाप्यसौ चोदित आनिपातात् न तत्र विद्वान् प्रकृतौ स्थितोऽपि निवृत्ततृष्णः स्वसुखानुभूत्या तिष्ठन्तमासीनमुतव्रजन्तं शयानमुक्षन्तमदन्तमन्नं स्वभावमन्यत् किमपीहमानमात्मानमात्मस्थमतिर्न वेद यदि स्म पश्यत्यसदिन्द्रियार्थं नानानुमानेन विरुद्धमन्यत् नमन्यते गुरुण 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 न मन्यते वस्तुतया मनीषी स्वाप्नं यथोत्थायतिरोदधानं पूर्वं गृहीतं गुणकर्मचित्रमज्ञानमात्मन्यविक्तमङ्ग निवर्तते पुनरीक्षयैव न गृह्यते नापि विसृज्य आत्मा यथा हि भानो हृदयो नृचक्षुषां तमो निहन्यान्न तु सद्विधत्ते एवं समीक्षा निपुणा सती मे हन्यात्तमिस्रं पुरुषस्य बुद्धेः एष स्वयं ज्योतिरजोऽप्रमेयो महानुभूतिः सकलानुभूतिः एकोऽद्वितीयो विरामे येनेषिता वागसवश्चरन्ति एतावानात्मसम्मोहो यद्विकल्पस्तु केवले आत्मनृते स्वमात्मानमवलम्बो न यस्य हि यन्नामाकृतिभिर्ग्राह्यं पञ्चवर्णमबाधितं व्यर्थेनाप्यर्थवादोऽयं द्वयं पण्डितमानिनां योगिनोपक्वयोगस्य युञ्जतः काय उत्थितैः उपसर्गैर्विहन्येत तत्रायं विहितो विधिः योगधारणया कांश्चिदासनैर्धारणान्वितैः तपोमन्त्रौषधैः कांश्चिदुपसर्गान्विनिर्दहेत् कांश्चिन्ममानुध्यानेन नामसङ्कीर्तनादिभिः योगेश्वरानुवृत्त्या वा हन्यादशुभदाञ्छनैः केचिद्देहमिमं धीरः सुकल्पं वयसि स्थिरं विधाय विविधोपायैरथयुञ्जन्ति सिद्धये न हि तत्कुशलादृत्यं तदा यासो ह्यपार्थकः अन्तवत्त्वाच्छरीरस्य फलस्येव वनस्पतेः योगन्निषेवतो नित्यं कायश्चेत् कल्पतामियात् तच्छ्रद्दध्यान्नमतिमान् योगमुत्सृज्य मत्परः योगचर्यामिमां योगी विचरन्मदपाश्रयः नान्तरायैर्विहन्येत निःस्पृहः स्वसुखानुभू इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामेकादशस्कन्धेष्टाविंशोऽध्यायः श्रीकृष्णार्पणमस्तु